Jai Shri Krishna. The 86th Dashakam is composed in the Vrittam called Sraddhara. It contains 21 letters in each pada. Salvo Bhaishmi Vivahe Yadubala Vijidaschandrachudadvimanam Vindan Saubham Samayi Tvai Vasati Gurun Svatpurim Abhyabangshit प्रद्युम्नस्तम् निरुन्धन् निखिलयधुपटैर्न्यग्रहीतुग्रवीर्यम् तस्यामात्यम् द्युमन्तम् व्यजनि च समरः सप्तविंशत्यहान्तः तावत्त्वम् रामशाली त्वरितमुपगतः खण्डितप्रायसैन्यम् सौभेशम् तम् न्यरुन्धा स च किल गदया शार्गमभ्रंशयते मायातादम् व्यहिंसीदपि तव पुरतस्तत्त्वयापि क्षणार्धम् नाज्ञायीत्याहुरेके तदिदमवमतम् व्यास एवेन्यषेधीत् क्षिप्त्वा सौभम् गदाचूर्णितमुदगनिधौ मंशुसाल्वे विचक्रेणोत्कृत्ते तन्त्रवक्त्र प्रसभमभिपतन् ते कौमोदक्याहतोऽसावपि सुकृतनिधिश्चैद्यवत्प्रापतैक्यम् सर्वेषामेष पूर्वम् त्वयि धृतमनसाम् मोक्षणार्थोऽवतारः त्वय्यायातेऽथ जाते किल कुरु सदसि द्यूतके संयथायाः क्रन्धन्त्यायाज्ञसेन्या सकरुणमकृथा शीलमालाम् अनन्ताम् अन्नान्तप्राप्त शर्वांशजमुनिचकित द्रौपदी चिन्तितोत प्राप्तः शाखानमश्नन् मुनिगणमकृता तृप्तिमन्तम् वनान्ते युद्धोद्योगेऽथ मन्त्रे मिलति सति वृतः फल्गुनेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो द्यूतकृत् पाण्डवार्थम् भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते गौरवेण व्यावृण्वन् विश्वरूपम् मुनिसदसि पुरीम् क्षोभयित्वा गतो भूः जिष्णो स्वम् कृष्णसूतः खलु समरमुखे बन्धुघाते दयालुम् खिन्नम् तम् वीक्ष्य वीरम् किमिदमयि सखे नित्य एकोऽयमात्मा को वद्य कोऽत्र हन्तादधिगवदभियम् प्रोज्यमय्यर्पितात्मा धर्म्यम् युद्धम् चरेति प्रकृतिमनयता दर्शयन् विश्वरूपम् भक्तोदंसेऽथ भीष्मे तव धरणिबरक्षेपकृत्यैकसक्ते नित्यम् नित्यम् बिबिन्दत्ययुतसमधिकम् प्राप्तसादे च पार्थे निःशस्त्रत्वप्रतिज्ञाम् विजहतरिवरम् धारयन् क्रोधशाली वाधावन् प्राञ्जलिम् तम् नत शिरसमथो वीक्ष्य मोदादपागाः युद्धे द्रोणस्य हस्ती शिररणभगदत्तेरितम् वैष्णवास्त्रम् वक्षस्याधत्तचक्रस्थगितरविमहाः प्रार्थयत् सिन्धुराजम् नागास्रे कर्णमुक्ते क्षितिमवनमयन् केवलम् कृत्तमौलिम् तत्रापि पार्थम् किमिव न हि भवान् पाण्डवानाम् अकार्षीत् युद्धादौ तीर्थगामी स खलु हलधरो नैमिषक्षेत्रमृच्छन् अप्रत्युत्थायि सूतक्षयकृधतसुतम् तत्पदे कल्पयेत्वा यज्ञघ्नम् वल्कलम् पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणमशमम् वीक्ष्य यातः पुरीम् ते
संसुप्तद्रौपदे यक्षपणः तदियम् द्रौणिमेत्यत्वदुक्त्या तन्मुक्तम् ब्राह्ममस्त्रम् समहृतविजयो मौलिरत्नम् च जह्रे उच्चित्यैवाण्डवान्हा पुनरपि च विशत्युत्तरागर्भमस्त्रे रक्षन्नङ्गुष्ठमात्र किल जठरमहाशक्रवाणिर्विभो त्वम् धर्मौघम् धर्मसूनोरविददखिलम् छन्दमृत्युः स भीष्मः त्वाम् पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कल ब्रह्मभूयम् तैयाज्ञाताश्वमेधैस्त्रिभिरतिमहितैर्धर्मजम्बूर्णकामम् सम्प्राप्तो द्वारकाम् त्वम् पवनपुरपते पाहि माम् सर्वरोगात्. Thanks for watching. Let's continue the spiritual journey. Jai Shri Krishna.